नमस्ते विद्या भगिनी, आरम्भम्। पठामि संस्कृतं नित्यं, वदामि संस्कृतं सदा, ध्यायामि संस्कृतं सम्यक्, वन्दे संस्कृतमातरम्। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी, वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। वन्दे वृन्दावनचरं वल्लवी जनवल्लभं, जयन्ती सम्भवं धाम वैजयन्ती विभूषणम्। कौसल्या भगिनी, आरम्भं करिष्यामि वा? अस्तु। 3 श्लोकः। स विष्णुरिव लोकानां तपनस्तेजसामिव, समुद्र इव रत्नानां सतामेकाश्रयो भवत्। वसुदेवस्य विषये इदानीं वयं पश्यामः, अन्वयक्रमं पश्यामः। इदानीं कः अभवत्? क्रियापदम् अभवत्। तत्र कः अभवत्? सः वसुदेवः अभवत्। कथं भूतः सः? एकाश्रयः सः। केषाम् एकाश्रयः? सतां सज्जनानां। कथम् इव? लोकानां विष्णुः इव। अनन्तरं तेजसां तपनः इव, रत्नानां समुद्रः इव इति। अतः तत्र उपमा दृश्यते। अन्वयं पश्यामः। सः लोकानां विष्णुरिव तेजसां तपनः, तपनः इत्युक्ते सूर्यः इव, रत्नानां समुद्रः इव, सताम् एकाश्रयः अभवत् इति। इत्युक्ते वसुदेवस्य आश्रये समस्तजनाः निर्भयाः आसन् इति विषये। इदानीम् अत्र विष्णुः इति दत्तमस्ति, तस्य विषये एक लघु श्लोकं वयं सर्वे जानीमः। यतः सर्वाणि भूतानि भवन्त्यादियुगागमे, यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये, तस्य लोकप्रधानस्य जगन्नाथस्य भूपते इति वयं दृष्टवन्तः। तादृशः आसीत् वसुदेवः इति वक्तुम् एषः श्लोकः। इदानीम् 31 श्लोकं पश्यामः। प्रख्यात विभवे पत्न्यौ तस्य पूर्वं प्रजापतेः, रोहिणी देवकी रूपे मनुष्यत्वे बभूवतुः। बभूवतुः इति एव क्रियापदं, बभूवतुः इति द्विवचने अस्ति। अत्र एतद् वसुदेवस्य पूर्वजन्म वृत्तान्तस्य विषये वयम् इदानीं पश्यामः। प्रथमे अन्वय रचनां पश्यामः। के बभूवतुः? पत्न्यौ। कस्य पत्न्यौ? वसुदेवस्य पत्न्यौ। कीदृशस्य वसुदेवस्य? पूर्वं प्रजापतेः। पूर्वं कश्यप प्रजापतिः इति जन्मं प्राप्तवान् आसीत् सः, अतः पूर्वं प्रजापतेः इति अत्र अस्ति। कीदृश्यौ पत्न्यौ? प्रख्यात विभवे। प्रख्यात इत्युक्ते प्रसिद्धतया इति, विभवे इत्युक्ते विशेषतया इति। अनन्तरं कथं भूते बभूवतुः? रोहिणी देवकी रूपे। कदा ते बभूवतुः? मनुष्यत्वे इति। पूर्वम् अन्वयं, पूर्वं प्रजापतेः तस्य प्रख्यात विभवे पत्न्यौ मनुष्यत्वे रोहिणी देवकी रूपे बभूवतुः। पूर्वं सुरभिः अदितिः इति द्वे भार्ये आस्तां कश्यप प्रजापतेः। अस्मिन् जन्मनि ते एव मनुष्यरूपे देवकी रोहिणी इति सम्भूते इति वयं दृष्टवन्तः। तावदेव भगिनी।
विद्या भगिनी अन्म्यूट् कृत्वा वदतु। नमः सर्वेभ्यः। वयं स्वामी वेदान्तदेशिक विरचित यादवाभ्युदय महाकाव्यस्य प्रथमं सर्गं पठन्तः स्मः इदानीं। तत्र अस्माभिः 31 श्लोकाः अधीताः। अत्र वंशावलिः वर्णिता। चन्द्रवंशे लब्धजन्मानः ये राजानः आसन्, साक्षात् श्रीमन्नारायणादारभ्य अनन्तरं चन्द्रः, बुधः, ततः परं पुरूरवसः आरभ्य वंशावलिः अत्र वर्णिता। पुरूरवाः, नहुषः, ययातिः, यदुः, यदोः वसुदेवः जन्म अलभत। वसुदेवस्य विषये वर्णनमस्ति। अत्र तस्य नामकरणम् इत्यादिकं कथम् आनकदुन्दुभिः इति नाम 27 श्लोकः। 27तमात् श्लोकाद् वसुदेवस्य विषये अस्ति। वंशे समभवत् तस्य यदोः वंशे, पूर्वं यदोः नाम उक्तं किल, तस्य यदोः वंशे समभवत् वसुदेवः क्षितीश्वरः। सः एव प्राग्भवे पूर्वतनजन्मनि, यथा इदानीं कौसल्या भगिनी पुनस्मारणं कृतवती, प्राग्भवे पूर्वतनजन्मनि सः जनकः आसीत्। देवदानवयूथयोः, देवदानवसमूहयोः सः जनकः। इदानीं मानवानां जनकतुल्य किल, पितृतुल्यः सः राजा अभवत्। पुनः तस्य जन्मनः अवसरे वेलायाम् आनकानां दुन्दुभीनाम् एतेषां दिव्य निस्वनः जातः, श्रुतः। अतः तस्य नाम आनकदुन्दुभिः इति अभवत् इति 28तमः श्लोकः। अनन्तरं सः धर्मी। अतः यदा वसुदेवस्य शासनकालः, तदा रजोगुणतः तमोगुणतः विनिवृत्ता भूः धर्मोच्छ्वासवती बभूव इति दृष्टम् अस्माभिः। सर्वत्र धर्मः विलसितः जातः। अनन्तरं सः कथं राज्यं परिपालितवान् इति उपमाद्वारा दर्शितमस्ति। अत्र अद्यैव अस्माभिः सः श्लोकः पठितः। सः लोकानां विष्णुः इव, तेजसां तपनः इव, रत्नानां समुद्रः इव सताम् एकाश्रयः अभवत्। सकलसाधुजनानाम् आश्रयः जातः, सः आश्रयीभूतः जातः। तस्य पत्न्यौ एव रोहिणी देवक्यौ पूर्वं ते एव सुरभिः अदितिः च इति, इदानीं रोहिणी देवकी रूपे मनुष्यत्वे जन्म प्राप्तवत्यौ। अद्यतनश्लोकं पश्यामः। अत्रापि श्लेषस्य बहु सुन्दरप्रयोगः कृतः अस्ति स्वामी वेदान्तदेशिकेन। कथं तयोः पत्न्योः परस्पर अन्योन्य अनुरागभावः आसीत् इति। इदानीं वयं श्लोकं पठिष्यामः। अक्षुद्रगतिशालिन्योः अक्षुद्रगतिशालिन्योः तयोरन्योन्यसक्तयोः
ऐकरस्यमभूत्पत्या ऐकरस्यमभूत्पत्या गंगा यमुनयोरिव गंगा यमुनयोरिव अक्षुद्रगतिशालिन्योस्तस्योरन्योन्यसक्तयोः ऐक्यरस्यमभूत्पत्या गंगा यमुनयोरिव। सकृत् दर्शनेन एव वयं सरलम् अर्थम् अवगच्छामः। यथा गंगा यमुनयोः संगमः भवति, ऐक्यं भवति, कुत्र समुद्रे पुनः पुनः अन्योन्यं परस्परमपि, तथैव अनयोः परस्पर अनुरागः अपि आसीत्। वसुदेवे अपि तयोः एकाश्रयः आसीत् इति, अनुरागभावः आसीत् इति। किन्तु अत्र श्लेषस्य पदानां प्रयोगे चमत्कृतिः या अस्ति तस्य सौन्दर्यं वयमत्र सम्यक् आस्वदितुं शक्नुमः। इदानीं पदच्छेदं कुर्मः आदौ। अक्षुद्रगतिशालिन्योः तयोः अन्योन्यसक्तयोः ऐक्यरस्यम् अभूत् पत्या गंगा यमुनयोः इव। एकमेव क्रियापदमस्ति अभूत्। किम् अभूत्? ऐक्यरस्यम् अभूत्। कर्तृपदमस्ति एतत् ऐक्यरस्यम्। कयोः ऐक्यरस्यम्? तयोः, देवकी रोहिण्योः। कीदृश्योः तयोः? आरम्भे श्लोकस्य प्रथममेव पदम् अक्षुद्रगतिशालिन्योः। पुनः इतोपि एकं विशेषणपदं तयोः इत्यस्य विशेष्यस्य अन्योन्यसक्तयोः। केन सह ऐक्यरस्यम् अभूत्? पत्या वसुदेवेन सह। अत्र उपमा याः कृते प्रश्नः कयोः इव? गंगा यमुनयोः इव। इदानीम् अन्वयवाक्यं कथं भवति? अक्षुद्रगतिशालिन्योः अन्योन्यसक्तयोः तयोः गंगा यमुनयोः इव पत्या सह इति अध्याहृतम् ऐक्यरस्यम् अभूत्। इदानीम् एतानि सर्वाणि अपि पदानि वयं पश्यामः। अक्षुद्रगतिशालिन्योः अन्योन्यसक्तयोः इति एतत् पदं पत्या सह इति अपि तत्र श्लेषः अस्ति। सर्वमपि तयोः इति रोहिणी देवक्योः अपि गंगा यमुनयोः इति उभयत्र अपि अन्वयं प्राप्नुवन्ति एतानि पदानि। कथम् इति वयं प्रतिपदार्थे तद् इतोपि स्पष्टम् अवगन्तुं शक्नुमः। प्रतिपदार्थं पश्यामः। प्रथमं पदम् अक्षुद्रगतिशालिन्योः। क्षुद्र इत्युक्ते बहु बहवः अर्थाः। अधमा, क्रूर, कृपण, अल्प। अत्र लिङ्गं न दर्शितं यतः एतद् विशेषणपदं भवति। विशेष्यस्य लिङ्गानुगुणं तस्य लिङ्गं भवति। भगवान् श्रीकृष्णः गीतायाम् अर्जुनं वदति किल, क्षुद्रं हृदय दौर्बल्यं त्यक्तोत्तिष्ठ परन्तप इति। क्षुद्रं तत्र अधमम् इति, कृपणम् इति अर्थः। अत्र अस्मिन् सन्दर्भे पदद्वयम् अत्र अर्थरीत्या संगच्छते। क्रूरः इति एकः अर्थः, अल्पः इति अपरः अर्थः। पत्नीद्वयपक्षे नदीद्वयपक्षे इति अस्माभिः उभयत्र अपि अर्थस्य अन्वयः करणीयः। तर्हि पत्नीद्वयपक्षे अक्षुद्रगतिशालिन्योः इत्यस्य कः अर्थः? गतिः इति पदस्य अर्थः बुद्धिः इति।
शाली शालिनी इत्युक्ते शीलं तस्य अभ्यासः गुणः इति वक्तुं शक्नुमः। शिष्यः आज्ञा पाल एतद् एवं शाली इति सर्वदा तद् यदा पुनः पुनः एकं कार्यं करोति तर्हि शाली शालिनी इति तत्र मतु अर्थे ताच्छील्ये मतु प्रत्ययः भवति, इनि प्रत्ययः भवति, मतुबर्थीयः इनि प्रत्ययः भवति। अक्रूर बुद्धिशालिन्योः तयोः कथमस्ति बुद्धिः? अक्षुद्रा बुद्धिः, बुद्धिः क्रूरा न, बहु मृदु मृदुबुद्धिः तयोः। नदीपक्षे कथं भवति? नदीद्वयपक्षे गंगा यमुनयोः पक्षे अक्षुद्रम् इत्युक्ते अनल्पम्, अल्पं नास्ति। प्रवाहः महान् प्रवाहः, वयं पश्यामः गंगायाः प्रवाहः कथमस्ति इति। अनल्पप्रवाहवत्योः इति नदीपक्षे नदीद्वयपक्षे भवति। अनल्पप्रवाहवत्यौ द्वे नद्यौ तयोः अनल्पगतिः इति अत्र गतिः एव, नद्योः गतिः। अस्तु, अत्र शाल् इति पदस्य क्रिया धातुः शाल्यते। दीप्तौ इति एकः अर्थः, श्लाघायाम् इति अपि अर्थः। दीप्तौ इत्युक्ते यथा वयं वदामः रमते राजते, सः अर्थः अत्र ग्रहीतव्यः। तर्हि शाल्यते शाल्येते, एते द्वे अपि शाल्येते। के द्वे? रोहिणी देवक्यौ, अनन्तरं गंगा यमुने। द्वितीयं पदं पश्यामः, अन्योन्यसक्तयोः। सक्त इति चेत् युक्त इति, रागः अस्ति द्वयोः मध्ये, संगमः अस्ति इति अर्थः। संज संगे इति धातुतः निष्पन्नम् एतत् पदं सक्त इति पदं। संजति इति क्रिया, सक्त इति क्तप्रत्ययान्तं पदम्। एते द्वे अपि परस्परम् आसक्ते स्तः, परस्परम् अनयोः स्नेहः वर्तते। तर्हि अन्योन्य सक्तयोः इत्युक्ते अन्योन्य अनुरक्ते ते द्वे तयोः इति पत्नीद्वयपक्षे। नदीद्वयपक्षे अन्योन्य संसृष्टयोः, साक्षात् मेलनं भवति किल, द्वयोः संसृष्टे मिलिते स्तः। कुत्र? प्रयागे। इदानीं प्रयागराजः इति वदामः, तत्र गंगा यमुनयोः संगमः भवति, मेलनं भवति, तत् संसृष्टिः इति। एवं द्वयोः तयोः देवकी रोहिण्योः गंगा यमुनयोः इव, इव इति पदम् अत्र उपमा अस्ति किल, अत्र अतः एतानि विशेषणपदानि नद्योः विषये अपि अन्वयं प्राप्नुवन्ति, देवकी रोहिण्योः इति पदेन सह अपि सम्बन्धं प्राप्नुवन्ति। इव पत्या सह, अत्र अपि श्लिष्टप्रयोगः। पतिः वल्लभः, वल्लभेन वसुदेवेन सह, द्वयोः अपि वल्लभेन वसुदेवेन सह। कथं नदी विषये पतिः भवति? सागरः सरित्पतिः उच्यते। सरितां पतिः सरित्पतिः समुद्रः। सरित्पतिना समुद्रेण सह एकोदकत्वं प्राप्नुतः। गंगायाः रसः आस्वादः भिन्नः स्यात्, यमुनायाः च भिन्नः स्यात्, किन्तु यदा द्वे अपि संगच्छतः अनन्तरं पुनः समुद्रे तयोः प्रवेशः भवति, तदा लवणरसः एव सर्वत्र किल, तत्र पृथक्त्वं न भवति, पार्थक्यं न भवति तयोः। तादृशं नदीद्वयपक्षे वयं द्रष्टुं शक्नुमः। रसः इति पदस्यापि कथम् अत्र श्लेषप्रयोगे
ऐकरस्यम् इति प्रयोगः अस्ति किल रसः इति पदस्य आस्वदनस्नेहनयोः इति अर्थः तर्हि जलस्य पक्षे आस्वाद अर्थः भवति पत्नीद्वयपक्षे स्नेहः इति अर्थः स्वीक्रियते अतः रागः रसः इति पदस्य रागः प्रेम स्नेहः इति अर्थाः अनन्तरं जलपक्षे कट्वम्ल मधुर लवण तिक्त कषाय रसाः षड् रसाः सन्ति किल तद् आस्वाद अर्थक रसः शब्दः अभूत् अभवत् इदानीं वयं तात्पर्यं अन्वयम् एकवारं पठित्वा अनन्तरं तात्पर्यं पुनः पश्यामः अक्षुद्रगतिशालिन्योः अन्योन्यसक्तयोः तयोः गङ्गायमुनयोः इव पत्या ऐकरस्यम् अभूत् यथा सततं प्रवहन्त्यौ गङ्गायमुने संगत्य सरित्पतिना समुद्रेण सह लवणरसोदकत्वं प्राप्नुतः रसोदकत्वं लवणरसोदकं रस उपेतम् उदकं भवति किल लवण रसः एव तस्मिन् जले भवति समुद्रजले तत्र पुनः पृथक् अभिज्ञानं न भवति गङ्गायाः वा यमुनायाः वा अन्य नदीनां तथा सर्वाः अपि नद्यः सरित्पतिं समुद्रं प्राप्य लवणरसोदकत्वं यथा प्राप्नुवन्ति तथा अनयोः विषये अपि अत्र प्रोक्तं तथैव परस्परस्नेहासक्ते देवकी रोहिण्यौ परस्परम् आसक्ते स्तः ते द्वे अपि पत्या वसुदेवेन सह अभिन्न प्रीतिपात्रे भूत्वा आस्ताम् तयोर्मध्ये ईर्ष्याभावः वा असूयाभावस्य अभावात् एवं तयोर्मध्ये अपि पुनः पत्या वसुदेवेन सह अपि ते द्वे अनुरक्ते आस्ताम् अत्र एकम् अवलोकनयोग्यविषयः अस्ति पतिशब्दस्य विषये तात्पर्ये एव वाक्यमस्ति पश्यामः पत्या वसुदेवेन सह इति तृतीया प्रयोगे पत्या इति अस्ति पति शब्दस्य इकारान्त हरिणा इति तत्र हरिणा कपिना गिरिणा इत्यत्र भिन्नरूपम् अत्र तृतीया एकवचने एव किन्तु सरित्पतिना सह इति अस्ति किल तद् कथम् इति चेत् समासान्ते पतिशब्दः हरिशब्दवत् रूपं प्राप्नोति किन्तु पृथक् पतिशब्दः तु एवं भिन्नरूपे एव वर्तते इदानीं वयं विशेषांशः कः अत्र वयं दृष्टवन्तः नद्योः अन्योन्यसक्तत्वं संसृष्टिः मेलनं यदस्ति तद् वयं प्रयागे गंगा यमुना संगमात् अवगच्छामः पदविवरणं पश्यामः अक्षुद्रगतिशालिन्योः वयं दृष्टवन्तः मतुमर्थीयः यः तद्धितप्रत्ययः भवति यथा बलमस्य अस्ति इति बलवान् गुणः अस्य अस्ति इति गुणवान् ज्ञानमस्य अस्ति इति ज्ञानवान् शक्तिः अस्याः अस्ति इति शक्तिमती अत्र एतेषु प्रयोगेषु मतुब् वतुप् इति प्रत्ययः भवति किन्तु इनि इति प्रत्ययः अपि अपरः प्रत्ययः समानमत्वर्थीयः इनि प्रत्ययः इति वदामः बली गुणी तथैव ताच्छील्ये इनि प्रत्ययः इति वदामः पुनः पुनः यः एकं कार्यं अभ्यस्य पुनः पुनः करोति तस्य शीलं भवति तस्य गुणः भवति सा क्रिया तर्हि तद् ताच्छील्ये इनि प्रत्ययः इति वदामः अत्र यथा गतिशालिन्यौ गतिशालिनी पुल्लिङ्गः चेत् गतिशाली इति भवति तर्हि ताच्छील्ये क्षुद्रा गतिः क्षुद्रगतिः क्षुद्रगत्या शाल्येते इति
क्षुद्रगतिशालिन्यौ न क्षुद्रगतिशालिन्यौ नञ् तत्पुरुषसमासः अक्षुद्रगतिशालिन्यौ तयोः वाक्ये श्लोके षष्ठी प्रयोगः अस्ति अतः तयोः अन्योन्यसक्तयोः अन्यश्च तयोः समाहारः अन्योन्यम् अन्योन्यं सक्तिः आसक्तिः किल स्नेहः ययोः ते अन्योन्यसक्ते तयोः गंगा यमुनयोः गंगा च यमुना च गंगा यमुने द्वंद्व समासः इतरेतर द्वंद्वः तयोः ऐकरस्यम् अत्रापि तद्धित प्रयोगः एकः रसः इत्यत्र तु विशेषणपूर्वपदम् एकरसस्य भावः ऐक्यरस्यं भावार्थे तद्धित प्रत्ययः अभूत् लुङ् लकारः अभूत् अभूताम् अभूवन् इति रूपं भवति एवम् अत्र अत्यन्तं सुन्दर श्लेष प्रयोगद्वारा कथं कविः उपमां दर्शयति पत्नीद्वयस्य गुणवर्णनं नदीद्वयस्य च तत्र उपमां कथं दर्शयति इति वयं दृष्टवन्तः श्लोकमेकवारं पठामः अक्षुद्रगतिशालिन्योः तयोरन्योन्यसक्तयोः ऐक्यरस्यम् अभूत्पत्या गंगा यमुनयोरिव अद्य वयम् एकमेव श्लोकं पठितुं शक्नुमः अग्रिम बुधवासरे पुनः श्लोकद्वयं पठामः कवितार्किक सिंहाय कल्याण गुणशालिने श्रीमते वेंकटेशाय वेदांत गुरवे नमः सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् शान्ति शान्ति शान्तिः